हरिओम्मा अत्र भवतां समेसामपि स्वागतम् अत्र विधीयते ई स्नातकोत्तर पाठशालायां अयि भो मित्राणि छात्राश्च भवन्तः सर्वेऽपि जानन्ति यत् स्नातकोत्तरी पाठशाला माध्यमेन ज्योतिषगणितस्य तावत् अध्ययनम् अध्यापनं च अस्माभिः क्रियते। प्रसंगेस्मिन् अद्यतनीयं यत् पत्रं वर्तते प्रथमपत्रं तत्र ग्रहलाघवाख्यं नाम करणग्रन्थं निर्धारितं वर्तते। इदानीं करणग्रन्थेस्मिन् अर्थात् ग्रहलाघवेस्मिन् अद्यतनीयः यः नवमः पाठः वर्तते रविचन्द्रयोः मन्दफलानयनं भवतां समक्षं तावत् उपस्थापयामि। प्रत्येकस्यापि पाठस्य अस्ति किमपि उद्देश्यं, न केवलम् एकमेव उद्देश्यं भवति अपि तु बहूनि उद्देश्यानि भवन्ति प्रत्येकस्यापि पाठस्य। उद्देश्यानां परिपूर्तिः केन प्रकारेण भवितुं शक्नोति, कथम् अस्माभिः एतस्य अध्ययनं करणीयं, क्रियते वा, एतद् ज्ञानम् उद्देश्यमाध्यमेनैव प्राथम्येन अस्माभिः कर्तुं शक्यते। अस्य पाठस्य बहूनि उद्देश्यानि सन्ति, अर्थात् मन्दफलानयने नैपुण्यम् आगमिष्यति। अस्य पाठस्य अध्ययनेन तावत् मन्दफलानयने मन्दफलस्यानयनं कथम् अस्माभिः कर्तव्यम्, एतस्मिन् पक्षे नैपुण्यम् आगमिष्यति। एवमेव रविचन्द्रयोः मन्दफलस्य संस्कारः कथं भवति इति, अस्मिन् कर्मणि तावत् दक्षः भविष्यति इति, अर्थात् मन्दफलस्य संस्कारः केन प्रकारेण करणीयः, कस्मिन् तावत् ग्रहे कः संस्कारविशेषः भवति, कथं मन्दफलस्य अनेनम् अस्माभिः कर्तुं शक्यते, एवमेव मन्दफलस्य गणितीयप्रक्रियायां कुशलो भविष्यति, अर्थात् करणग्रन्थे मन्दफलस्यानयनं केन प्रकारेण प्रतिपादितं वर्तते, कथं च अस्माभिः करणीयम्, एतद् ज्ञानम् अत्र सारल्येन तत्र भवितुं शक्नोति। एवमेव न केवलं लिखितरूपेण अपि तु क्षेत्रेण अर्थात् आलेखमाध्यमेनैव मन्दफलस्य ज्ञानं कथं कर्तुं शक्यते, कथं च भवति इति, इत्यत्र तावत् मन्दफलज्ञाने निपुणः भविष्यति। एवमेव बहूनि अन्यान्यपि उद्देश्यानि सन्ति। अयि भो मित्राणि छात्राश्च सूर्यादिग्रहाणां साधनम् एव ज्योतिषशास्त्रस्य प्रमुखलक्ष्यं तावद् भवति। मध्यमाधिकारे प्राथम्येन तावत् मध्यमग्रहस्य आनयनम् अस्माभिः कर्तुं शक्यते, क्रियते च। एवमेव ग्रहमाध्यमेनैव ज्योतिषशास्त्रे किमपि वर्णितं वर्तते। एवं वक्तुं प्रभवामि यत् सूर्यादिग्रहाणाम् अनयनं साधनम् इव ज्योतिषशास्त्रस्य मुख्याधारा वर्तते। ग्रहं विहाय शास्त्रस्यास्य गणितफलादिसम्बन्धिनः कार्यम् अस्माभिः न कर्तुं शक्यते। एवं ज्योतिषशास्त्रस्य उद्देश्यसिद्धे ग्रहस्पष्टीकरणे मन्दफलस्य आवश्यकता प्राथम्येन अस्माभिः अनुभूयते। वस्तुतः स्पष्टग्रहाश्रितम् एव इदं शास्त्रं प्रतिपादितं वर्तते। ग्रहाणां स्पष्टीकरणं स्पष्टतया कथं कर्तुं शक्यते, कथं रविचन्द्रयोः स्फुटीकरणम् अस्माभिः कर्तुं शक्यते, एवं च सूर्यचन्द्रौ स्फुटौ स्यातां मान्देनैकैव कर्मणा कथं प्रतिपादितं वर्तते। मान्दं कर्मैक अर्केन्दुः सिद्धान्तग्रन्थेषु यथा प्रतिपादितं वर्तते तस्य संसिद्धिः कथं भवितुं शक्नोति वा, अयं यः खलु मान्दम् अर्थात् मन्दफलविशेषं वर्तते तस्य संसाधनं केन प्रकारेण शास्त्रेषु अङ्गीकृतं वर्तते, एतद् ज्ञानम् अत्र अस्माभिः सारल्येन कर्तुं शक्यते। न केवलं रविचन्द्रयोः अनेने एव मन्दफलस्य संस्कारविशेषः क्रियते, एवं च पञ्चताराग्रहाणां संसाधनेपि चतुर्णां संस्कारेपि मन्दफलस्य प्रयोगः मन्दफलस्यानयनम् अस्माभिः क्रियते, शास्त्रेषु वर्णितं च वर्तते। रविचन्द्रयोः संस्कारे शीघ्रोचस्याभावात् केवलं मन्दफलसंस्कारेण सिद्धिः जायते। तावत् प्राथम्येन अस्माकं मनसि समायाति किं नाम मन्दफलमिति, कथं मन्दफलस्य तावत् विवेचनम् अस्माभिः कर्तुं शक्यते। एवमेव मध्यमन्दस्पष्टग्रहयो अन्तरं तावत् मन्दफलं भवति, अर्थात् मन्दोचेन अपकृष्टो अन्तरितो यावत् फलविशेषम् आनयति तदेव मन्दफलम् इति भवति। मन्दोच् प्रतिवृत्ति अन्तरितो यः ग्रहः वर्तते
तयोर्मध्ये मध्यम मंदस्पष्टमयोर्मध्ये यत्किमपि मानविशेषं वर्तते फलोत्पादनं च भवति तज्ज्ञानमेव मंदफलेनैव संज्ञया अस्माभिः प्रदीयते। अस्माकं पूर्वाचार्यैः मंदफलं तदेव प्रतिपादितम् इति। यदि सैद्धांतिक दृष्टिया भगोले कक्षावृत्ते गणितागतो मध्यम ग्रह अदृश्य मंदोचेन अपकृष्टो जावदंदरितो भवति तदेव मंदफलमिति संज्ञा भवति। वस्तुतः प्राचीन सिद्धांतानुसारेण अहर्गणवशात् अनुपातेन आगता मध्यम ग्रह कक्षावृत्ते भूवृत्ते सिद्ध्यन्ति। यस्य केन्द्रं भूकेन्द्रे भवति परंतु भ्रमणवृत्तस्य प्रतिवृताख्यस्य वास्तविकं केन्द्रं भूकेन्द्राद् अन्यत्र भवति इति। तत्तु मन्दान्तफलज्या तुल्यान्तरे भवति। अतस्मादेव कारणात् मन्दप्रतिवृत्तेस्मिन् यः स्यात् प्रदेशः प्रतिमण्डलस्य दूरे भुवः तस्य मन्दोचेति संज्ञा प्रतिपादितं वर्तते शास्त्रेषु। आचार्यभास्करेण प्रतिपादितं भूकेन्द्राद् मन्दप्रतिवृत्तस्तद्वत् दूरतरं स्थानं तावत् मन्दोचसंज्ञकं भवति। परम मंदफलस्य ज्या मंदान्तफलज्या भवति। गणितागत ग्रह वास्तविक ग्रहयोर् भ्रमण वृत्तयोः अंतर्वशात् मंदोचकृत आकर्षणेन भूपृष्ठस्थो दृष्टा गणितागतं ग्रहं दृष्ट्युपलब्धस्थले न पश्यति। अतः तयोर् एव अंतरं मंदकर्मणि तावत् मंदफलं भवति। पश्यन्तु आचार्य भास्करेण कीदृशी परिभाषा कीदृशं तावत् लक्षणं च प्रतिपादितं वर्तते। भूमेर मध्ये खलु भवल्यात् स्यापि मध्यम यतः स्यात् यस्मिन् वृत्ते भ्रमति खचरो नास्य मध्यम कुमध्ये भूस्थो दृष्टा नहि भवलये मध्यतुल्यं प्रपश्येत् तस्मात् तज्ज्ञैः क्रियतैः तदो फलं मध्यखेते। दो फलं मध्यखेते एवमेव अस्माकं शास्त्रे प्रतिपादितं वर्तते। यदि च अस्माभिः पाठ्यग्रंथानुसारेण विचारः क्रियते विचार्यते चेत् तत्र प्रतिपादितं वर्तते आचार्य ग्रहलाघवकारिण गणेशदैवज्ञेन मंदोचं ग्रहवर्जितं निगदितं केन्द्रं तदाख्यं बुधैः केन्द्रे स्यात् स्मरणं फलं क्रियतुलादि यथो विधेयं रभे केन्द्रं तद्भुजभागखे चरलवो घ्ना नखास्ते पृथक् तद्गोंसोन नगेशुभि परिहृताः तेंसादिकं स्यात् फलम्। एवं सम्यक्तया तावत् छन्दसि इदं प्रतिपादितं वर्तते यत् कथं केन्द्रस्यानेन अस्माभिः कर्तव्यं मन्दोचात् ग्रहरहितं कार्यं तथा मन्दकेन्द्रम् आगच्छति। एवं विद्वद्भिः तावत् केन्द्रपदेन तस्य संज्ञा प्रदत्ता। एवमेव तद्ग्रहस्य मन्दोचं मन्दोचेन तत्तद्ग्रहेण रहितं यत्तत् स्यात् तत्तत् मन्दकेन्द्रं भवति। न केवलं रवेः मन्दफलमिव मन्दोचकेन्द्रमिव अत्र सिध्यति अपि तु चन्द्रादीनां ग्रहाणां पञ्चताराग्रहाणां च संसिद्धिः यत्र भवितुं शक्नोति। अनेन प्रकारेण तावत् रवेः मन्दफलायनेन तावत् प्रतिपादितं वर्तते। यदि चन्द्रस्य मन्दफलं विचार्यते चन्द्रस्य कृते पृथक् रूपेण तावत् मन्दफलानेन प्रतिपादितं वर्तते। येन प्रकारेण सूर्यस्य केन्द्रसाधनं कृतम् अस्माभिः कर्तुं शक्यते क्रियते वा तथैव अत्रापि भवितुं शक्नोति। क्रियते च केन्द्रसाधनं सर्वेषां ग्रहणं तादृग्रूपैव अस्माकं शास्त्रे वर्णितं वर्तते। तया एव रीत्या अस्माभिः एतस्य संसाधनं कर्तुं शक्यते। चन्द्रफल मन्दफलानेन विषये आचार्येण प्रतिपादितं यत् विधो केन्द्र दुर्भागष्ठो न निघ्नः खरामः पृथक् तन्नखांसो नितैश्च रसाक्षैर्हृतास्ते लवाद्यं फलं स्यात् रविन्दुः स्फुटौ संस्कृतौ तश्च ताभ्यां। रविन्दुः तावत् स्फुटौ संस्कृतौश्च ताभ्यां ताभ्यां काभ्यां मन्दफलाभ्याम् इति। यदि एतस्य व्याख्या अस्माभिः क्रियते एतस्य व्याख्यानं च यदि अस्माभिः उपस्थाप्यते चेत् किं भवति अर्थात् विधोः अर्थात् तावत् चन्द्रस्य संसाधने चर्भुजान्तर्देशान्तर इति फलत्रय संस्कृतस्य चन्द्रस्य यदि केन्द्रभुजांश षष्ठांशरहितगुणितः अर्थात् त्रिंशत् तावत् पृथक् स्थापितः एवं तन्नखांशोनितैः रसाक्षैः हृतः भाजितः तदा विधोः लवाद्यमंसादिकं फलं स्यात्।
एवमेव ताभ्यां फलाभ्यां संस्कृतौ संस्कृता संस्कृता संस्कारितौ रविन्दु अर्थात रविचंद्रौ च स्फुटौ भवतः। अनेन प्रकारेण बहूनि पारिभाषिक पदान्यपि यत्र वर्तन्ते, यतो हि सिद्धांत शास्त्रे पारिभाषिक पदानां बाहुल्यं तत्र वर्तते। मंदफलेन सामान्य रूपेण मंद पदस्य कोऽपि परायः, इतज् ज्ञानमपि पाठेस्मिन् प्रतिपादितं च वर्तते, भवन्तः जानन्त्यपि। अनेन प्रकारेण मंदोचस्य कल्पनाचार्येण येन प्रकारेण कृता, किं नाम मंदोचमिति, कथं मंदोचस्य अनेन अस्माभिः कर्तुं शक्यते, एवमेव मंदान्तफलज्ञा इत्यस्य कः अभिप्रायः तत्र वर्तते, कथम् एतस्य संसाधनं वाचार्येण स्वीकृतं वर्तते, एवमेव स्वदेशरेखादेशयोः यदन्तर्विशेषं देशान्तरं तस्य संसाधनमपि अवश्यमेव करणीयं पाठेस्मिन्। एवं पश्यन्तु तावत् कीदृशं गणितीयस्वरूपम् अत्र आचार्येण स्वीकृतं वर्तते। यदि मन्द रविमन्दफलसूत्रात्मकं स्वरूपम् अस्माकं समक्षं समायाति तदा पश्यन्तु तावत् केन प्रकारेण अंशादिभुजानां विंशतिविशोधनेन नवभिर्विभाजिते सति एतस्य उपलब्धिः तावत् अस्माकं समक्षं भवति। पुनः च श्लोके यस्मिन् येन प्रकारेण प्रतिपादितं सूत्रात्मकमिदं भवतां पुरस्तात् तावत् सन्दृश्यते। यदि उदाहरणम् अस्माभिः दृश्यते कथं केन प्रकारेण च, तर्हि पश्यन्तु तावत् यदि कल्प्यते मध्यं सूर्यः तावत् एतादृशं स्वरूपं तस्य भवति, अर्थात् वृश्चिके त्रयोदशांशे सप्तचत्वारिंशत् कला त्रयोविंशतिविकलात्मकं वर्तते। यदि मन्दोचं यत् मन्दोच मष्टोद्रयांशः भवेत्, यदि एतस्य परिकल्पना यथा शास्त्रेषु अङ्गीकृता वर्तते ततः विशोधनं क्रियते चेत् सूर्यस्य मन्दकेन्द्रं भवति, अर्थात् मन्दोचेन रहितः यः मध्यं ग्रहः तस्य स्वरूपं पश्यन्तु तावत् कथं भवति, अर्थात् तुलायां तावत् चत्वारि अंशपरिमिते द्वादशकलायां सप्तत्रिंशत् विकलायां च एतस्य स्वरूपं जायते। यदि एतस्य केन्द्रं राशित्रयेण अधिकत्वात् फलम् अनेन राशिषड्विशोध्यः तदा भुजः निर्मीयते, भुजसंसाधनस्य या प्रक्रिया शास्त्रेषु प्रतिपादितं वर्तते भुजोनं त्रिभम् इत्यादिपदेन, तया एव रीत्या यदि भुजस्य संसाधनं क्रियते चेत् अंशादिभुजः चतुस्त्रिंशत् अंशपरिमितम् एवं च द्वादशकला सप्तत्रिंशत् विकलात्मकं मानं समायाति। पुनश्च नवभिर्यदि विभज्यते चेत् लब्धि अंशादिः प्राप्यते यथा भवतां समक्षं तावत् स्वयमेव दृश्यते। अनेन प्रकारेण अंशाधिलब्धिः विंशतिसङ्ख्यया विशोध्य यदि लब्धेन गुणितं तदा एतस्य स्वरूपं पश्यन्तु तावत् गुणितादि गुणभाजनादिकं क्रिया यथासमाकं प्राचीनशास्त्रे प्रतिपादिता वर्तते, गोमूत्रिका विधिना तेषाम् अपवर्तनं गुणनं भाजनादिकं च सर्वमपि गणितशास्त्रे प्रतिपादितं वर्तते। तया एव रीत्या यदि एतस्य अपवर्तितं तदा गुणफलं कीदृशं वर्तते पश्यन्तु तावत्। अनया एव गणितक्रियया अस्माकं रवेः संसार रवेः मन्दफलस्य संसाधनं तावत् प्रतिपादितं वर्तते। यदि अंशादिकं फलम् अस्माभिः आनीयते चेत् तस्य स्वरूपं कथं भवति, यद् मन्दफलम् एक सार्ध एक अंशपरिमितम् एव अत्र आगच्छति यथा उदाहरणे स्वीकृतं वर्तते। यदि तस्य संस्कारविशेषः क्रियते चेत् वृश्चिकराशौ द्वादश अंशे त्रयस्त्रिंशत् कलायां चतुश्चत्वारिंशत् विकलात्मकं मानं समायाति। अनेनैव प्रकारेण न केवलं चन्द्रस्यैव उदाहरणम् अस्माभिः भवतां समक्षम् उपस्थाप्यते तावत्, तथा च चन्द्रस्यैव चन्द्रस्यापि एवमेव प्रतिपादितं वर्तते। यदि चन्द्रोचं तत्र तुलाराशौ चतुर्दश अंशे द्वाविंशतिकलायां सप्तविंशतिविकलात्मकं मानं स्वीकृत्य यदि त्रिफल संस्कृतचन्द्रस्य ग्रहणम् अत्र क्रियते, त्रिफल नाम इति तावत् चरफलादिकं संस्कृतं यत् चन्द्रमानम् आयाति तत्तु एवं प्रतिपादितं वर्तते। यदि त्रिफल संस्कृतचन्द्रः चन्द्रोचेन विशोध्यते चेत् चन्द्रस्य मन्दकेन्द्रं किं भवति, अर्थात् मीनराशौ तावत् एकोनत्रिंशत् अंशपरिमिते चतुःपञ्चाशत् कलादिकं मानं तत्र वाति। यदि तस्य भुजांशः संसाध्यते कथं, यथा दोस्त्रिभुवनं त्रिभुर्ध्वम् इत्यादि पूर्वमेव शास्त्रेषु अङ्गीकृतं वर्तते प्रतिपादितं च वर्तते, तर्हि तस्य भुजांशमानम् एवं शून्यांशात्मकं पञ्चकलात्मकं
एकोन चत्वारिंशत् विकलात्मकं च सुकृतं वर्तते। यदि मे त्रिंशत् संख्येन विशोध्यते चेत् यः शेषः आयाति तस्य षष्ठांशः यदि गृह्यते यद् मानम् आगच्छति अन्यत्रं तत्र अस्थापिते सति पुनः अस्यैव विंशति भागः क्रियते पुनश्च षट्पञ्चाशत् संख्यायां विशोध्यते चेत् तस्य स्वरूपं पृथक् भवति। एवं एक जातीयं क्रियते अर्थात् साजात्य तस्य प्रयोगः क्रियते एवं कृते सति यत् चन्द्रफलं मानं समागच्छति तद्वशात् चन्द्रस्य स्पष्टीकरणम् अस्माकं शास्त्रेषु प्रतिपादितं वर्तते एवं भवति। अयि भो मान्याः छात्राश्च ज्योतिषानुरागिणश्च गणित क्रियायां उपपत्ति तावत् संजायते उपपत्तिरेव तावत् मूलं वर्तते उपपत्ति ज्ञानं विना गणितस्यास्य न किमपि प्रयोगम् अस्माकं शास्त्रेषु अङ्गीकृतं वर्तते। ग्रहाणां स्पष्टीकरणस्य यः खलु मूलरूपेण आधारस्तम्भः वर्तते स तु वर्तते संस्कारविशेषः अर्थात् ग्रहाणां स्पष्टीकरणे मन्दशीघ्रफलादीनां देशान्तर चरान्तर उदयान्तर प्रभृतीनां बहूनां संस्काराणां तत्र संस्कारः क्रियते संस्क्रियते संस्कृतो ग्रहः एव दृष्टिपलब्धा भवति अथवा तस्य स्पष्टीकरणं संस्कारविशेषेनैव अस्माभिः कर्तुं शक्यते। तत्र यदि रविचन्द्रयोः आनमनं केवलं मन्दफलेनैव भवति कथमिति कथं मन्दफलेनैव रविचन्द्रौ स्फुटौ भवतः एतस्य यदि विचारः अस्माभिः क्रियते चेत् किं भवति शीघ्राख्यतुङ्गास्य तयोरभावात् अर्थात् शीघ्रोचस्य अभावात् रविचन्द्रयोः तावत् मन्दफलेनैव स्फुटौ भवतः। यदि शीघ्रोचस्य अभावः भवति तर्हि तस्य धनर्णसंस्कारः न कदापि अस्माभिः कर्तुं शक्यते। अतस्मादेव कारणात् आचार्येण मन्दं कर्मैकमर्कन्दोः सूर्यसिद्धान्ते प्रतिपादितं वर्तते अत्रापि आचार्येण एवमेव स्वीकृतं वर्तते। एवं यदि मन्दफलस्य उपपत्ति ज्ञानम् अस्माभिः क्रियते चेत् किं भवति तत्र सर्वप्रथमम् आलेखमाध्यमेन समायां भूमौ अभीष्टत्रिज्यामितेन वृतम् आलिख्य दिगाङ्कितं कुर्यात् अर्थात् तस्य तत्र वृतौ अङ्कनादिकम् अर्थात् अंशात्मकं मानं कलात्मकं मानं वा अङ्कनं कर्तव्यम्। एवं पूर्वात् प्रभृति मेषादीन् राशीन् परिकल्प अर्थात् राशीणां परिकल्पनापि तत्र अस्माभिः क्रियते एवमेव तत्र मन्दोचस्य कल्पना अपि तत्र क्रियते मन्दोचस्य राशियात्मकं लिप्तात्मकं चिह्नं कृत्वा तो भूमध्यं यावद् रेखां कुर्यात् तत्र मध्यात् ग्रह परममन्दफलज्या परिमितं सूत्रं निःसार्ज चिह्नं कार्यं तत्चिह्नात् तद्वृत्तम् उत्पद्यते तद् मन्दप्रतिमण्डलं भवति तस्य यद् ऊचता अर्थात् तस्य यः ऊचः तदेव मन्दोचपदेन अस्माकं शास्त्रे गृहीतं वर्तते। एवमेव तत्र परममन्दफलज्याभ्यासार्थेन यद्वृत्तम् उत्पद्यते तन्मन्दनीचो च वृत्तं तदपि भागाङ्कितं च वर्तते। एवं प्रतिमण्डलोच प्रदेशात् तद्वृत्तम् अनुलोमं ग्रहप्रदेशम् मानीय ग्रहचिह्नं तस्य मध्यं कारयति। एवं स्थिते परिधेः प्रतिमण्डलपरिधेश्च सम्पातो यः तत्र पारमार्थिको ग्रहः ननु सम्पातत्रयं तिष्ठति तेषां मध्ये कथं मनी नैव भवितव्यम्। ऊचरेखायाः कक्षामण्डलपरिधेश्च यः सम्पातः तस्माज्जावति दूरे मध्यमो ग्रहः स्थितः तावत्येव दूरे प्रतिमण्डलम् अतः तत्र ऊच्यतो भुजज्या गृहीता कक्षामण्डलप्रतिमण्डलयोः तुल्या भवति सा भुजज्या स्वमन्दपरिधिवृत्ते तच्चापं मन्दफलं च भवति। अनेनैव प्रकारेण शास्त्रेषु तावत् रविचन्द्रयोः मन्दफलायान्नयनम् अङ्गीकृतं च वर्तते प्रतिपादितं च वर्तते। मन्दफलानां संसाधनं तावत् प्राथम्येन निरूपितं वर्तते। यद्यपि सिद्धान्तग्रन्थेषु यदि परम्परा अस्माभिः दृश्यते चेत् किं भवति मन्दपरिधिनामानेनम् अस्माकं शास्त्रे वर्णितं वर्तते तेषां स्फुटीकरणं कथं कर्तव्यं कथं च भवति इति एतत् प्रतिपादितं वर्तते। यतोहि मन्दपरिधिः तु यत् प्रतिपादितं वर्तते
यः मन्दपरिधिः तावत् भवति स तु मध्यमरूपेण प्रतिपादितं वर्तते। तेषां स्फुटत्वं कथं कर्तुं शक्यते, तेषां स्फुटज्ञानं वा कथं भवेत्। केन्द्रपदेन केन्द्रवशात् केन्द्रध्वजज्यवशात् तावत् कथं तेषां मध्ये अन्तरम् उत्पद्यते, ह्रासवृद्धिश्च सञ्जायते, एतद् ज्ञानं वा अत्र शास्त्रेषु अङ्गीकृतं वर्तते। यदि स्फुटपरिधिज्ञानं भवति तर्हि स्फुटपरिधिज्ञानवशात् ग्रहाणां भुजच्यादि यथा संसाधनम् अस्माभिः कृतं तद्वशाच्च फलस्य संसाधनं वा कर्तुं शक्यते। अत्रापि आचार्येण बहुधा विभज्य तावत् कर्णग्रन्थस्य या परम्परा भवति, कर्णग्रन्थेषु येन प्रकारेण च निर्माणं वा क्रियते, कर्णग्रन्थपदस्य यदि अभिप्रायः अस्माभिः दृश्यते, अस्माकं गुरुवर्यैः तावत् प्रतिपादितं वर्तते यत् कर्णपदस्य यः अभिप्रायः लोके गृह्यते स तु कार्यस्य संसाधनं यया रीत्या भवेत्, येन कार्यस्य संसाधनं भवेत् तदेव कारणम् इति, अर्थात् सारल्येन येन माध्यमेनैव ग्रहणं संसिद्धिः अस्माभिः कर्तुं शक्यते तदेव करणम् इति भवति। तावत् एतस्य प्रयोगं शास्त्रकारेण सारल्येन अस्माभिः ग्रहाणां संसाधनं भवेत् इति कृत्वा तावत् स्थापितम्। यद्यपि स्थौल्यम् अत्र भवति, स्थौल्यमानम् अपि आगच्छति, सूक्ष्मरूपेण यदि एतस्य संसाधनम् अस्माभिः क्रियते चेत् तस्य करणागतमाने किमपि अन्तरं भजति, परञ्च अस्माकं शास्त्रेषु यदि अल्पश्रमेण अल्पव्ययेन ग्रहाणां संसाधनं केन प्रकारेण भवेत् इत्यस्य कृते तावत् मन्दफलादीनां शीघ्रफलादीनां करणरीत्या सारल्येन च गणितक्रियया च संसाधनं प्रतिपादितं वर्तते। यदि अस्माभिः परम्परया एतस्य ज्ञानं क्रियते चेत् सारल्येन अनेनैव विधिना तावत् सारणीनिर्माणमपि वर्तते, सारिणीषु यत् फलं प्रतिपादितं वर्तते, सारिण्यां च यत् किमपि उपदिष्टं च वर्तते तावत् मकरन्दप्रभृतिसारिणीग्रन्थेषु करणग्रन्थम् अवलम्ब्येव तावत् फलविभाजनं कृतं वर्तते। दशभिः कुत्र विभाजनं, कुत्रचित् नवभिः विभाजनं संस्क्रिय परं मन्दफलं, ततः ग्रहाणां पदविशेषात्, ग्रहाणां पदज्ञानविशेषात्, ग्रहाणां भुजज्या कोज्या साधनवशाच्च फलप्रतिपादितं वर्तते। तया एव रीत्या अस्माभिः ग्रहाणां फलसंसाधनं कर्तुं शक्यते। अयि भो मित्राणि छात्राश्च, अनेन प्रकारेण मन्दफलस्य चर्विचन्द्रयोः मन्दफलानयनम् अस्माभिः कर्तुं शक्यते। एतस्य निदर्शनम् अपि शास्त्रेषु अङ्गीकृतं प्रतिपादितं च वर्तते। यदि पाठस्यास्य तात्विकरूपेण अन्वेषणम् अस्माभिः क्रियते अन्वेष्यते चेत् किं भवति, सारांशिकारूपेण यत् किमपि तावत् अस्माकं समक्षं समायाति स तु वर्तते यत् ग्रहाणां संसाधने ज्योतिषशास्त्रस्य यद् उद्देश्यं च प्रतिपादितं वर्तते अर्थात् ग्रहस्पष्टीकरणं, तत्र मन्दफलस्य आवश्यकता प्राथम्येन भवति इति। मन्दफलज्ञानं विना केन्द्रपरिवर्तनं भूकेन्द्रात् रविकेन्द्रायोर्मध्ये यदन्तरं समायाति, यश्च संस्कारविशेषः भवति तस्य परिकल्पना अस्माभिः न कर्तुं शक्यते। एवमेव सूर्यचन्द्रयोः साधने मध्यमस्पष्टयोः भौमादीनां संसाधने च मध्यममन्दस्पष्टग्रहयोः अन्तरं मन्दफलं भवति, अर्थात् मध्यममन्दस्पष्टयोः मध्ये किमन्तरं तत्र वर्तते भौमादिपञ्चताराग्रहेषु रविचन्द्रयोर्मध्ये वा, एतद् ज्ञानम् अत्र सारल्येन अस्माकं समक्षं समायाति पाठेस्मिन्। एवमेव सैद्धान्तिकदृष्ट्या भगोले कक्षावर्ते गणितागतो मध्यमो ग्रहः अदृश्यमन्दोचेन अपकृष्टो यावद् अन्तरितो भवति तदेव मन्दफलमिति, अर्थात् मन्दोचस्य परिकल्पना आचार्येण कृता वर्तते। कथम् एतस्य ज्ञानम् एतद् स्वरूपं वा अस्माकं शास्त्रे तु निर्धारितं वर्तते, इति ज्ञानम् एतस्य समग्रस्यापि विषयस्य ज्ञानमत्र सारल्येन अस्माकं समक्षं समुपस्थितो भवति। गणितागतग्रहवास्तविकग्रहयोः भगणवृत्तयोः अन्तर्वशात् मन्दोत्कृत आकर्षणेन
भूपृष्ठस्थो दृष्टा गणितागतम ग्रहम दृष्ट्युपलब्ध स्थले न पश्यति। अतः तयोः एव अंतरम मंद कर्मणि तावत् मंद फलम भवति। यतो हि भूपृष्ठस्थ जः दृष्टा भवति स तु करण संसक्तो ग्रहम पश्यति। यद्यपि अनुपातिको जः ग्रह समायाति स तु पृथक् आयाति। अन्योर्मध्ये यदंतरम समायाति तद्वशादेव अस्य संसाधनम् अस्माभिः कर्तुं शक्यते। एवमेव रविचंद्रयोः आनयनं केवलं मंदफल संसकारेणैव भवति। यतो हि पूर्वमेव मया प्रतिपादितं शीघ्राख्यतुङ्गस्य तयोरभावात्। शीघ्रोचस्य अभावात् रविचंद्रयोर्मध्ये केवलं मान्दं कर्मैकमेव क्रियते। अनेन प्रकारेण समग्रस्यापि पाठस्य अध्ययनेन एवं प्रतीयते एवं च अस्माभिः परिज्ञायते यत् मन्दफलं वस्तुतः ग्रहाणां स्पष्टीकरणे अवश्यमेव अस्माभिः अध्येतव्यं। यथा करणग्रन्थेषु प्रतिपादितं वर्तते तया एव रीत्या सारल्येन अस्माभिः एतस्य अध्ययनं समग्ररूपेण तावत् कर्तुं शक्यते। मन्ये तावत् अस्य पाठस्यास्य सम्पूर्तिः अत्रैव सञ्जायते। विरम्यते तावत्। जयतु संस्कृतं, जयतु भारतम्।